श्री यतिराजाय विवेकानंद सूरये सच्चित् सुख स्वरूपाय स्वामिने श्री गुरुभ्यो नमः। हरि ओम। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतार वरिष्ठाय रामकृष्णाय ते नमः। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्यास्वरूपान्तां शारदां प्रणमाम्यहम्। नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे। आचार्याः प्रणम्यन्ते। नमस्काराः। तर्हि प्रारभ्यते नौ इदानीं इदं तत्र पृष्टमासीत् यत् यदि वेदाः प्रमाणम् इत्यत्र प्रमाणपदोत्तरं या विभक्तिरस्ति तस्याः विभक्तेः अर्थः यदेकत्वं तदेकत्वं यदि प्रमाणत्वे अन्वेति तर्हि तत्र समस्या समागच्छति। का समस्या? यतोहि पूर्वमेव प्रतिपादितमासीत् यत् एक पदार्थे अपर पदार्थस्य संसर्गः संसर्गमर्यादया भासते, तर्हि एकत्वम् अपर पदार्थः भवति। एक पदार्थः भवति प्रमाणम्, न तु प्रमाणत्वम्। प्रमाणत्वं तु पदार्थतावच्छेदकं भवति। तर्हि पदार्थतावच्छेदके प्रमाणत्वे एक पदार्थस्य अपर पदार्थस्य संसर्गः संसर्गमर्यादया कथं भासेत, अन्वयः न संभवति इति प्रश्नः। तत्र प्रश्ने एवं समाहितम् यत् अयं नियमः सार्वत्रिकः न भवति। व्युत्पत्तिवैचित्र्यात् केषुचित् स्थलेषु पदार्थतावच्छेदकेऽपि अन्वयः भवति। यथा तत्र एकम् उदाहरणं प्रतिपादितं, सम्पन्नो व्रीहिरिति। सम्पन्नो व्रीहिः इत्यत्र व्रीहि पदार्थे एकत्वान्वये बोधिते तात्पर्यं तथा नास्ति। तात्पर्यं नास्ति, तात्पर्य विरुद्धं बोधितं भवति। अतएव तात्पर्यानुसारी बोधन व्यवस्थायाम् एतत् स्वीकर्तव्यं भविष्यति यत् तत्र एकत्वं यदस्ति तद् एकत्वं व्रीहौ नान्वेति। यतोहि एक व्रीहि संपन्नता बोधनार्थं संपन्नो व्रीहिः इति वाक्यं न केनचिदपि प्रयुज्यते, अपितु व्रीहि मात्रस्य संपन्नता बोधनार्थं तथा प्रयुज्यते। तथा च यदि व्रीहि मात्रस्य संपन्नतां बोधयितुं संपन्नो व्रीहिः इति वाक्यं प्रयुज्यते, तर्हि एतत् स्वीकर्तव्यं यत् व्रीहि पदोत्तरं या
एक या सुविभक्तिः तस्याः विभक्तेरर्थः एकत्वं तदेकत्वं व्रीहौ नान्वेति किन्तु व्रीहित्वे अन्वेति। किन्तु व्रीहित्वे अन्वेति। व्रीहित्वं तु पदार्थभूतं नास्ति, किन्तु व्रीहित्वं पदार्थतावच्छेदकं भवति। तथा च इदं समागच्छति यत् अत्र पदार्थे अन्वयः न भवति पदार्थान्तरस्य, किं तर्हि पदार्थतावच्छेदके अन्वयः भवति। अवगतं वा? तर्हि अनयैव रीत्या अत्रापि वेदाः प्रमाणम् इत्यत्रापि प्रमाणपदोत्तरं यासु विभक्तिः तस्याः विभक्तेः यः अर्थः योऽयमर्थः एकत्वं भवति तदेकत्वं प्रमाणत्वे अन्वेति न तु प्रमाणे। तदेकत्वं प्रमाणत्वे अन्वेति न तु प्रमाणे इति स्वीकर्तव्यम्। सति चैवं यदि प्रमाणत्वे अन्वेति तत्र काचिदपि समस्या नास्ति। तदेव अत्र प्रतिपाद्यते। तथैव अत्र भवितव्यम्। यदि च नाम अनया रीत्या पदार्थतावच्छेदके पदार्थान्तरान्वयबोध स्वीकारे यदि काचन समस्या प्रतिभाति तर्हि तदानीं प्रकारान्तरेण पदार्थे एव पदार्थान्तरान्वयः स्वीकर्तव्यः। तथा च संपन्नो व्रीहि इत्यत्र व्रीहि पदोत्तरं सुविभक्तेः योऽयमर्थः एकत्वं तदेकत्वं यदि व्रीहित्वे नान्वेति किन्तु व्रीहावेव अन्वेति परन्तु न तु साक्षादन्वेति अपितु स्वाश्रय प्रकृत्यर्थतावच्छेदकवत्व संबंधेन अन्वेति। स्वाश्रय स्वं नाम एकत्वं, तस्य आश्रयः प्रमाणत्वं। स्वाश्रयः प्रमाणत्वं तदेव प्रकृत्यर्थतावच्छेदकं भवति। तर्हि स्वाश्रयीभूतं यत् प्रकृत्यर्थतावच्छेदकं तदवत्व संबंधेन इदम् एकत्वं यः स्वर्थः भवति सः यदेकत्वं स्वर्थभूतं तद एकत्वं स्वर्थभूतं तस्मिन् व्रीहावेव अन्वेति। तर्हि अनया रीत्या पदार्थे एव पदार्थान्तरस्य अन्वयः सञ्जातः। तदेव उच्यते। यदि च स्वाश्रय प्रकृत्यर्थतावच्छेदकवत्व संबंधेन प्रकृत्यर्थ एव एकत्वान्वयः व्रीहित्वजातेः स्वरूपतः एव व्रीह्यादिपद शक्यतावच्छेदकतया अन्वयितावच्छेदक रूपेण अनुपस्थिते। तत्र वस्तुतः योऽयं नियमः प्रतिपादितः यत् पदार्थः पदार्थेन अन्वेति न तु पदार्थतावच्छेदक न तु पदार्थैकदेशेन। कुतस्तावदयं नियमः स्वीक्रियते? अत्रोच्यते वस्तुतः एतादृश नियम स्वीकारे किमपि औचित्यम् अस्ति। किं तदौचित्यम् अस्ति? किमर्थम् एतादृशः नियमः स्वीक्रियते? तत्र उच्यते अन्वयितावच्छेदक रूपेण यस्य उपस्थितिः तत्रैव पदार्थस्य अन्वयः भवति। यस्य अन्वयितावच्छेदक रूपेण उपस्थितिः भवति तत्रैव अन्यस्य कस्यचन अर्थस्य अन्वयः भवति। यस्य तु पदार्थतावच्छेदक रूपेण उपस्थितिर्नास्ति तत्र अन्वयः न भवति। तर्हि पश्यतु, व्रीहिपदात् यदा उपस्थितिः संजायते तर्हि कस्य उपस्थितिः संजायते? व्रीहित्व विशिष्टायाः व्रीहि व्यक्तेरुपस्थितिर्जायते। व्रीहित्व विशिष्टायाः व्रीहि व्यक्तेः उपस्थितिर्जायते। तर्हि यदि व्रीहौ अन्वेति पदार्थान्तरम् एकत्वं
तर्हि व्रीहेः अन्वयितावच्छेदकं यद्रूपं व्रीहित्वं तेन रूपेण व्रीहेः उपस्थितिस्तु जायते। अस्माद्धेतोः व्रीहौ एकत्वान्वयः संगतः, परन्तु व्रीहित्वस्य अन्वयितावच्छेदकरूपेण उपस्थितिर्न भवति। किं कारणं? यतोहि व्रीहित्वं स्वरूपतः भासते। व्रीहित्वस्य उपरि कश्चन धर्मः प्रकारतया न भासते, तथा च व्रीहित्वस्य उपरि कश्चन धर्मः प्रकारतया न भासते इत्यस्मात् धेतोः व्रीहित्वं प्रकारतया व्रीहित्वस्य व्रीहित्वं स्वरूपतः एव भासते, व्रीहित्वे कश्चन धर्मः विशेषणीभूय न भासते इत्यस्मात् हेतोः इदं स्वीकर्तव्यं यत् व्रीहित्वस्य अन्वयितावच्छेदकरूपेण उपस्थितिर्न भवति। तर्हि यस्य अन्वयितावच्छेदकरूपेण उपस्थितिर्न भवति तत्र कस्यचन अन्यस्य पदार्थस्य अन्वयः न भवति, पदार्थान्तरस्य अन्वयः न भवति। कुतः एषः नियमः स्वीक्रियते? यत् अन्वयितावच्छेदकरूपेण उपस्थितिरपेक्षिता। तत्र इदं कारणमस्ति यत् यदि पदार्थैकदेशेऽपि पदार्थान्तरान्वयबोधः स्वीकृतः स्यात् तर्हि घटत्वस्य नित्यतां बोधयितुं नित्यो घटः इति वाक्यस्यापि प्रयोगः सम्यक् तया स्वीकार्यः भवेत्। यतोहि नित्यो घटः इति उच्यमाने, नित्यो घटः इति वाक्यं यदस्ति तद्वाक्यं बाधितार्थकं भवति, यतोहि घटः नित्यः न भवति। तर्हि घटः नित्यः न भवति इत्यस्मात् हेतोः घटे नित्यता नैव बोध्यते, घटस्य नित्यता नैव अवबुद्धा भवति, घटे नित्यतायाः अन्वयो न भवति। तर्हि नित्यो घटः इति वाक्ये प्रयुज्यमाने नित्यपदार्थस्य यदि घटत्वे अन्वयः क्रियते, नित्याभिन्न घटत्वाश्रयः घटः इति बोधः यदि स्वीकर्तव्यः स्यात् तर्हि एतादृशो बोधस्तु अबाधितः। अत्र तु काचित् समस्या नास्ति, यतोहि घटत्वं तु नित्यं भवति, घटत्वं जातिः, जातिस्तु नित्या भवति। तर्हि नित्यो घटः इति वाक्यमपि प्रमाणं स्यात्, परन्तु नित्यो घटः इति वाक्यस्य प्रामाण्यं न कश्चिदपि स्वीकरोति, न कश्चिदपि स्वीकर्तुम् अर्हति। अतएव नित्यो घटः इति वाक्यस्य प्रामाण्यं न स्यात् इति धिया एतत् स्वीकर्तव्यं यत् अन्वयितावच्छेदकरूपेण यस्य उपस्थितिः तत्रैव अन्वयितावच्छेदकरूपेण यस्य उपस्थितिर्भवति तत्रैव पदार्थान्तरस्य अन्वयः भवति। यस्य तु अन्वयितावच्छेदकरूपेण उपस्थितिर्नास्ति तत्र पदार्थान्तरस्य अन्वयः न भवति। तर्हि घटत्वस्य अन्वयितावच्छेदकरूपेण अनुपस्थितत्वात् घटत्वे नित्यत्वान्वयः नैव कर्तुं शक्यः। किं वा घटत्वे नित्यस्य अभेदान्वयः न कर्तुं शक्यते। अवगतं वा? तर्हि अनया रीत्या तादृशी एव स्थितिरस्ति सम्पन्नो व्रीहिः इत्यत्रापि। यथा नित्यो घटः इत्यत्र पदार्थतावच्छेदके पदार्थान्तरान्वयबोधः अनुपपन्नः, तथैव सम्पन्नो व्रीहिः इत्यत्रापि पदार्थतावच्छेदके पदार्थान्तरान्वयबोधः अनुपपन्नः। तत्र कारणमिदं स्पष्टमेव कारणमिदमस्ति यत् उभयत्रापि अन्वयितावच्छेदकरूपेण उपस्थितिर्नास्ति। यथा घटत्वस्य अन्वयितावच्छेदकरूपेण अनुपस्थितत्वात् घटत्वे अन्वयः न संभवति, तथैव व्रीहित्वस्यापि अन्वयितावच्छेदकरूपेण अनुपस्थितत्वात् व्रीहित्वेपि
अन्वयः न सम्भवति एकत्वस्य। तर्हि अस्मिन् प्रश्ने समुपस्थिते गदाधरः ब्रवीति तर्हि किं करणीयं? तत्र एवं क्रियते यत् अन्येन सम्बन्धेन व्रीहावेव एकत्वान्वयः भवति। केन सम्बन्धेन? स्वाश्रय प्रकृत्यर्थतावच्छेदकवत्व सम्बन्धेन। स्वं नाम एकत्वम्, एकत्वस्य आश्रयः भवति व्रीहित्वम्, एकत्वस्य आश्रयः भवति व्रीहित्वम्। व्रीहित्ववत्ता विद्यते व्रीहौ, तर्हि स्वाश्रय प्रकृत्यर्थतावच्छेदकवत्व सम्बन्धेन एकत्वान्वयः व्रीहौ भवितुमर्हति। तर्हि यदि अनया रीत्या सम्पन्नो व्रीहि इत्यत्र पदार्थे पदार्थान्तरान्वयः स्वीक्रियते चेत् तर्हि सैव रीतिः वेदाः प्रमाणम् इत्यत्रापि स्वीकर्तव्या। तत्रापि प्रमाणपदोत्तरं या सुविभक्तिः तस्याः सुविभक्तेरर्थः यदेकत्वं तस्य एकत्वस्य स्वाश्रय प्रकृत्यर्थतावच्छेदकवत्व सम्बन्धेन प्रमाणे अन्वयः स्वीकर्तव्यः। स्वं नाम एकत्वम्, एकत्वाश्रयः प्रमितिकरणत्वम्। यतो हि वेदेषु विद्यमानं प्रमितिकरणत्वम् एकमेव, तर्हि स्वाश्रय प्रकृत्यर्थतावच्छेदकवत्व सम्बन्धेन एकत्वान्वयः प्रमाणे भवितुमर्हति, वेदे भवितुमर्हति, तत्र काचित् समस्या नास्ति। एतदेव ग्रन्थकारेण अत्र प्रतिपादितम्। यदि च स्वाश्रय प्रकृत्यर्थतावच्छेदकवत्व सम्बन्धेन प्रकृत्यर्थ एव एकत्वान्वयः व्रीहित्वजातेः स्वरूपतः एव व्रीह्यादिपदशक्यतावच्छेदकतया, व्रीहित्वजातिः स्वरूपतः एव व्रीह्यादिपदशक्यतावच्छेदिका भवति। अतएव अन्वयितावच्छेदकरूपेण तस्याः अनुपस्थितत्वात्, अन्वयितावच्छेदकरूपेण तस्याः उपस्थितिर्न भवति। यस्य अन्वयितावच्छेदकरूपेण उपस्थितिर्न भवति तत्र पदार्थान्तरान्वयः नैव स्वीकर्तुं शक्यः इति मन्यते। यदि भवान् एवं स्वीकरोति चेत् तदा प्रकृतेऽपि ईदृश्येव गतिः, अत्रापि ईदृशी एव गतिः। ईदृशी अत्रापि नाम वेदाः प्रमाणम् इत्यत्रापि ईदृशी एव गतिः। यथा मया प्रतिपादितं वेदाः प्रमाणम् इत्यत्रापि स्वाश्रय प्रकृत्यर्थतावच्छेदकवत्व सम्बन्धेन एकत्वान्वयः प्रमाणे भवितुमर्हति। केचन तावत् अन्ये दार्शनिकाः एवं वदन्ति यत् वस्तुतः सम्पन्नो व्रीहि इत्यत्र किं भवति, एकवचनेन एकम् एकत्वम् उपस्थितं न भवति, अपितु तेन एकवचनेन नानैकत्वानि उपस्थितानि भवन्ति। तेषां नानैकत्वानाम् एकैकशः व्रीहिव्यक्तिषु अन्वयः सम्भवति इति रीत्या सम्पन्नो व्रीहिः इत्यस्य साधुता भविष्यति। तेषां मतम् उद्धृत्य गदाधर भट्टाचार्यः निराकरोति यत्तु सम्पन्नो व्रीहिः इत्यादौ एकवचनोपस्थितानि नानैकत्वानि प्रत्येकं नानाव्रीहिषु अन्वीयन्ते। एकैकशः व्रीहिव्यक्तिषु नानैकत्वानि अन्वितानि भवन्ति इति यदि स्वीक्रियते इत्युक्तैव सामञ्जस्ये, यदि अनयैव रीत्या सामञ्जस्यं भवितुमर्हति तर्हि जातौ एकत्वभानोपगमो निरर्थकः। जातौ एकत्वभानस्य किमपि प्रयोजनं नैव प्रतिभाति, यतो हि जातेः स्वरूपमेव तादृशं भवति यत् जातिस्तु सैव उच्यते या अनेकेषु अनुगता भवति एका भवति। तर्हि अनेकेषु अनुगता भवति एका भवति इत्यस्माद् हेतोः यदिदम् एकत्वमस्ति तदिदम् एकत्वं जातौ तु सर्वथा एव भविष्यति। काचिदपि जातिः स्वीकृता तस्यां जातौ एकत्वम् अवश्यमेव भविष्यति। तर्हि एकत्वं यत् सर्वथा स्वयमेव अवगतं भवति, अवबुद्धं भवति, तस्य एकत्वस्य जातौ भानौ भानस्य किमपि प्रयोजनं न प्रतिभाति।
इति ते वदन्ति, ते दार्शनिकाः वदन्ति यत् एकवचनोपस्थितानि नानैकत्वानि तेषां नानैकत्वानाम् एकैकशः व्रीहिव्यक्तिषु अन्वयः कर्तुं शक्यते इति स्वीक्रियते। तत्र गदाधरः वदति तदसत्। अनया रीत्या संपन्नो व्रीहि इत्यत्र व्रीहिपदोत्तरम् एकवचनेन उपस्थितानां नानैकत्वानाम् एकैकशः सर्वासु व्रीहिव्यक्तिषु स्वीकारः सम्यक् न भवति, अनुचितः। कथम्? उच्यते भो सामान्यतया एकत्वं नैव अवबुध्यते। यथा एकत्वं भवान् अवगन्तुम् इच्छति तादृशम् एकत्वम् अत्र इष्टं नास्ति बोधयितुम्, अपि तु स्वसजातीयनिष्ठ भेद प्रतियोगितानवच्छेदक एकत्वरूप सजातीय द्वितीय रहितत्वम् एकवचनार्थः, न तु एकत्वमात्रम्। उच्यते यदा एकत्वम् अवबुध्यते तत्र एकत्वं सामान्यतया एकत्वं न बुध्यते, अपि तु एकत्वं यदा प्रोच्यते तस्य अर्थः भवति सजातीय द्वितीय रहितत्वं। यथा उच्यते अत्र घटः अस्ति, एकवचनं प्रयुज्यते, अत्र घटः अस्ति इति कथनं यदा भवति तदा कदा घटः अस्ति इति प्रयुज्यते, यदा तत्र एकः घटः भवति। यदि अनेके घटाः भवन्ति तदानीं तु अत्र घटाः सन्ति इति प्रयुज्यते इति प्रयोक्तव्यम्। एक घट सत्वदशायाम् एव अत्र घटः अस्ति इति प्रयुज्यते। तर्हि यदि अनेके घटाः सन्ति भवदुक्तरीत्या नानैकत्वानाम् एकवचनोपस्थितानां नाना व्यक्तिषु अन्वय स्वीकारे अनेक घट सत्वदशायामपि एक अत्र घटः अस्ति इति वाक्यस्य प्रामाण्यं भवेत्। यतोहि यदि अनेके घटाः सन्ति तदानीमपि एकवचनोपस्थितानां नानैकत्वानाम् एकैकशः सर्वासु व्यक्तिषु अन्वयः सम्भवति, अत एव अत्र घटोऽस्ति इति वाक्यस्य प्रामाण्यं भवेत्। तर्हि कीदृशम् एकत्वम् अत्र बोधनीयम्? गदाधरः ब्रवीति यत् सजातीय द्वितीय रहितत्वम्, सजातीय द्वितीय रहितत्वरूपम् एकत्वं बोधनीयम्। तत्र अनेक घट सत्वदशायां सजातीय द्वितीय रहितत्वं नास्ति, अतएव अत्र घटः अस्ति इति वाक्यस्य तस्मिन् स्थले प्रामाण्यं न भवति। तर्हि तादृशस्य वाक्यस्य प्रामाण्यं वारयितुम् एवं प्रोच्यते यत् तदानीमेव तस्य प्रामाण्यं भविष्यति यदा एक घट सत्वदशायाम् अत्र घटः अस्ति इति प्रयुज्यते। अनेक घट सत्वदशायां तु अत्र घटः अस्ति इति प्रयोक्तुं न शक्यते। तर्हि किमिदं सजातीय द्वितीय रहितत्वम् इत्यपि परिष्कर्तव्यम्। उच्यते स्वसजातीयनिष्ठ भेद प्रतियोगितानवच्छेदक एकत्वरूपं यदेकत्वं स्वसजातीयनिष्ठ भेद प्रतियोगितावच्छेदकं न भवति, प्रतियोगितानवच्छेदकं भवति। तादृशम् एकत्वम् एकवचनार्थः। तथा च पश्यतु, यत्र अनेके घटाः सन्ति तत्र अत्र घटः अस्ति इति न प्रयुक्तुं शक्यते, यतोहि तत्र एकः घटः यः गृहीतः तस्य घटस्य सजातीयाः अनेके घटाः भवन्ति। सजातीयनिष्ठः यः भेदः, कीदृशः भेदः?
एकत्ववान् न तदेकत्ववान् न इति भेदः। यतोहि प्रत्येकस्यां व्यक्तौ एकम् एकत्वं पृथक् पृथक् भवति। सर्वस्यामपि व्यक्तौ एकत्वं भवति, परन्तु सर्वस्यामपि घटव्यक्तौ विद्यमानं यदेकत्वं भवति तदेकत्वं भिन्नं भिन्नं भवति। यथा एकः घटः अस्ति नीलघटः, अपरः घटः अस्ति पीतघटः। नीलघटे विद्यमानं यदेकत्वं तद्भिन्नं, पीतघटे विद्यमानं यदेकत्वं तद्भिन्नं। तर्हि स्वसजातीयनिष्ठः यः भेदः तस्य भेदस्य प्रतियोगितावच्छेदकम् एकत्वं मा भूत् तदेकत्ववान् न इति भेदः आगन्तव्यः। तर्हि स्वसजातीयनिष्ठ भेद प्रतियोगितानवच्छेदकं यदेकत्वं तदेकत्वं भवति एकवचनार्थः। तर्हि एकत्र भूतलादौ एक घट सत्वदशायां स्वसजातीयनिष्ठ निष्ठः यः भेदः, स्वसजातीया व्यक्तिः का व्यक्तिर्भवति सैव व्यक्तिर्भवति, अन्या काचित् व्यक्तिस्तत्र नास्ति। यतोहि तत्र भूतले एक एव घटः विद्यते। तर्हि स्वसजातीया व्यक्तिर्भवति सैव व्यक्तिः। तस्यां व्यक्तौ विद्यमानो यो भेदः कश्चिदपि भेदः गृहीतः भवेत्, परन्तु तद् एकत्ववान् न इत्याकारकः भेदः नैव ग्रहीतुं शक्यः। यतोहि सा घटव्यक्तिः तदेकत्ववती एव भवति, अर्थात् तस्यां व्यक्तौ तद् एकत्वं विद्यमानमेव भवति। तस्यां व्यक्तौ तदेकत्वं विद्यमानमेव भवति। तर्हि यदि तस्यां व्यक्तौ तद् एकत्वं विद्यमानमेव भवति, तर्हि तद् एकत्ववान् न इति यः भेदः, तस्य भेदस्य तस्यां सजातीय व्यक्तौ विद्यमानता नास्ति। तथा च स्वसजातीयनिष्ठः यः भेदः तस्य भेदस्य प्रतियोगितावच्छेदकम् इदम् एकत्वं न भवति। प्रतियोगितानवच्छेदकम् इदम् एकत्वं भवति। तदिदम् एकत्वं सजातीय द्वितीय रहितत्वरूपम् एकत्वं भवति। अतएव तत्र स्थले अत्र घटः अस्ति इति वाक्यं प्रयुज्यते। तस्य वाक्यस्य प्रामाण्यं भवति। न तु एकत्वमात्रं, कुतः एकत्वमात्रं कुतो न बोध्यते, कुतो न बोध्यते एकवचनेन, तत्र कारणमिदम्। एकत्वमात्रं तु वस्तुमात्र साधारणं, सर्वमपि वस्तु एकं भवत्येव। तर्हि तस्य वस्तुमात्र साधारणेन अर्थतः एव लाभात्। एकत्वमात्रं तु वस्तुमात्र साधारणं भवति। तर्हि वस्तुमात्र साधारणं यदि अस्ति, यदि एकत्वम् अस्ति, तर्हि तत्तु स्वरूपतः एव लभ्यते। यदि स्वरूपतः एव लभ्यते तत्र तस्य अर्थतः एव लाभात् तस्य एकत्वस्य एकवचनेन बोधने किमपि महत्त्वं नास्ति, काचित् आवश्यकता नास्ति। अतएव तादृशम् एकत्वं नैव बोध्यते। कीदृशम् एकत्वं बुध्यते? तत्र केवलम् एतादृशम् एव एकत्वं बुध्यते, अवबोध्यते, यद् एकत्वं स्वसजातीय द्वितीय राहित्य रूपं भवति। अतएवाह अर्थतः एव लाभात्। पुनश्च स्वरूपतः यदेकत्वं विद्यते तस्य एकत्वस्य बोधनेन लाभः कः, उपयोगः कः? तादृश एकत्व बोधनेन किमपि प्रयोजनं न सिद्ध्यति, तस्य कश्चन उपयोगः नास्ति, अनुपयोगाच्च। तदेव उक्तम्, अनुपयोगाच्च। तथा बोधने कश्चन उपयोगः नास्ति, अनुपयोग एव विद्यते, अनुपयोगाच्च। तर्हि पश्यतु, अयम् अभिप्रायः। कश्चन ब्रवीति अत्र घटः अस्ति, न तु घटाः सन्ति। अत्र घटः अस्ति, न तु घटाः सन्ति। तर्हि अत्र घटः अस्ति, न घटाः सन्ति इति वाक्यं यदा प्रयुज्यते एक घटसत्वदशायाम् इदं वाक्यं सम्यक् भवति न वा?
इदं वाक्यं प्रमाणं भवति न वा, इदं वाक्यं तु प्रमाणं भवत्येव। तर्हि भवदुक्तरीत्या तु अस्य वाक्यस्य प्रामाण्यं न भवेत्, यतोहि न घटाः सन्ति इति कुतः प्रोच्यते। तत्र इदमेव स्वीकर्तव्यं यद् वस्तुतः एकत्वं यदुच्यते तदेकत्वं सजातीय द्वितीयरहितत्वरूपमेव भवति। तादृश एकत्वबोधनेन काचित् समस्या न भवति। तत्र पुनरपि एकम् उदाहरणं, वैदिकम् उदाहरणं प्रतिपादयति गदाधर भट्टाचार्य। वदति किमर्थं तावत् एतादृशम् एकत्वम् अवगन्तव्यं? तत्र कारणमिदं यत् पशुना यजेत इति वाक्यमस्ति। तर्हि पशुना यजेत इति वाक्यं यदा प्रयुज्यते, भवदुक्तरीत्या यदि एकवचनार्थः स्वीकृतः स्यात्, एकत्वमात्रमेव एकवचनार्थः, तर्हि यदि कश्चन एकेन पशुना यजते, अर्थात यदि एक पशुकर्णकः यागः अस्ति अथ च अनेक पशुकर्णकः यागः अस्ति, उभयत्रापि पशुना यजेत इति वाक्यस्य संगतिर्भविष्यति। यतोहि किमुक्तमस्ति? पशुना यजेत, एकत्वविशिष्ट पशुकर्णक यागः विधीयते। तर्हि एकत्वविशिष्ट पशुकर्णक यागः यदा विधीयते, तर्हि यदि यागे अनेकेषां पशूनाम् उपयोगः अस्ति, तर्हि सोऽपि यागः एक पशुकर्णकस्तु विद्यते एव। यदि अनेके जनाः समाहूताः, तदानीमपि एको जनस्तु समाहूत एव। यदि अनेक पशुकर्णकः यागः अस्ति, तदानीमपि एक पशुकर्णक यागस्तु भवत्येव। एक पशुकर्णकः यागस्तु तदानीमपि भवत्येव। तर्हि एक पशुकर्णकः यागः भवति, तेनैव अदृष्टलाभः भवति। अनेक पशुकर्णकेन यागेन अदृष्टसिद्धिर्न भवति इति सिद्धान्तः। तर्हि भवदुक्तरीत्या अनेक पशुकर्णक यागेनापि अदृष्टसिद्धिः स्यात्, एक पशुकर्णक यागेनापि अदृष्टसिद्धिः स्यात्। तर्हि इदं तु अत्यन्तम् असमञ्जसं भवति। अस्माकं यः पक्षः मदुक्तरीत्या तु यदा सजातीय द्वितीय राहित्य रूपम् एकत्वम् एकवचनार्थः स्वीकृतः, तदानीं तु काचित् समस्या नास्ति। यतोहि किं क्रियते? सजातीय द्वितीय रहितत्वं तदानीं न भविष्यति यदा अनेक पशुकर्णकः यागः केनचित् क्रियते। यतोहि तत्र सजातीयः द्वितीयोऽपि पशुः तत्र विद्यते। तर्हि सजातीय द्वितीय पशु सत्वदशायां वस्तुतः पशुना यजेत इति वाक्यस्य परिपालनं नैव विहितम्। अतएव अनेक पशुकर्णक यागात् अदृष्टसिद्धिर्न भविष्यति। एक पशुकर्णक यागादेव अदृष्टसिद्धिर्भविष्यति, तदेव उच्यते। अतएव पशुना यजेत इत्यादौ पशुनिष्ठ तादृश एकत्वस्य विवक्षितत्वात्। पशुनिष्ठ तादृश एकत्वस्य नाम सजातीय द्वितीय रहितत्वरूपस्य एकत्वस्य विवक्षितत्वात् अनेक पशुकर्णक यागात् अदृष्टसिद्धिर्न भवति। साजात्यं च अत्र यदुक्तमस्ति स्वसजातीय द्वितीय राहित्यं, तर्हि स्वसजातीय द्वितीय राहित्यं साजात्यं केन रूपेण ग्राह्यम् इति प्रश्नः समुपस्थितः भवति। गदाधरः ब्रवीति साजात्यं च स्वसमभिव्याहृत पदार्थ संसर्गित्व विशिष्ट प्रकृत्यर्थतावच्छेदकवत्वरूपेण। स्वसमभिव्याहृत पदार्थ संसर्गित्व विशिष्ट पदार्थतावच्छेदकवत्वरूपेण साजात्यं ग्राह्यम्। स्वसंभिव्याहृतं यत्पदं, स्वसंभिव्याहृतं यत्पदं तस्य पदस्य यः अर्थः तादृश अर्थ संसर्गित्व विशिष्टं यत्
प्रकृत्यर्थतावच्छेदकं भवति तादृश प्रकृत्यर्थतावच्छेदकवत्तरूपेण साजात्यम् अत्र विवक्ष्यते। यदा एवमुच्यते अत्र घटः अस्ति, अत्र घटः अस्ति, तर्हि तत्र स्थले समभिव्याहृतं किं पदमस्ति? अत्र इति पदमस्ति। तत्र अत्र पदस्य कः अर्थः? एतद्देश विद्यमानत्वम् अर्थः। तर्हि एतद्देश विद्यमानत्व विशिष्टं यद् घटत्वं समानाधिकरण संबंधेन वैशिष्ट्यं ने घटे घटत्वमपि विद्यते, तत्र घटे एतद्देश विद्यमानत्वमपि विद्यते। अतएव समानाधिकरण संबंधेन एतद्देश विद्यमानत्व विशिष्टं घटत्वं यत्र विद्यते स एव स्वसजातीयः भविष्यति। तर्हि एतादृशः सजातीयस्तु एका एव घटव्यक्तिः भविष्यति। एतादृशं साजात्यं तु केवलम् एकस्यामेव तत्र एतद्देश विद्यमानायां व्यक्तौ एव भविष्यति। तर्हि तस्यां व्यक्तौ एतद्देश विद्यमानायां घटव्यक्तौ एकत्वं विद्यमानमस्ति। पुनश्च एतद्देश विद्यमानायां घटव्यक्तौ एव साजात्यम् आयाति। तर्हि सजातीयः स एव भविष्यति। पूर्वमुक्तमासीत् कीदृशं स्वसजातीय राहित्यं विवक्षितं? स्वसजातीयनिष्ठ भेद प्रतियोगिता नवच्छेदक एकत्वं। तर्हि स्वसजातीयः सजातीया व्यक्तिः सैव व्यक्तिर्भविष्यति। तस्यां विद्यमानो यो भेदः तदेकत्ववान्न इत्याकारक भेदः स तु नैव धर्तुं शक्यते। यतो हि तत्र विद्यमानः यः भेदः तदेकत्ववान् भेदः कस्य एकत्वस्य भेदः, कस्य एकत्ववतः भेदः स्वीकर्तुं शक्यः? वस्तुतः यदेकत्वं पटादौ विद्यते देशान्तरे घटादौ विद्यते तदेकत्ववान्न इत्याकारकः भेदः धर्तुं शक्यः। तर्हि तस्य भेदस्य प्रतियोगितावच्छेदकं यदेकत्वं भवति तर्हि तदेकत्वम् अन्यः यः घटः, अन्यः यः पटः तत्र विद्यमानम् एकत्वं भवति। तर्हि अनवच्छेदकम् इदम् एकत्वं भवति। तर्हि अनवच्छेदकम् इदम् एकत्वं भवति। तर्हि स्वसजातीयनिष्ठभेद प्रतियोगितानवच्छेदकम् एकत्वम् इदं भवति। अतः एव लक्षणसमन्वयः भवितुमर्हति। एक सजातीय द्वितीयरहितत्वरूपम् एकत्वं बोध्यते। तथा च पश्यतु, पशुना यजेत इत्यत्र यदा पशुना यजेत इति वाक्यं प्रयुज्यते तत्र यदि कश्चन यागः अनेक पशुकर्णकः अस्ति, अर्थात् तस्मिन् यागे एकस्याः एव पशुव्यक्तेः उपयोगः नैव कृतः, अपि तु अनेकासां पशुव्यक्तीनाम् उपयोगः कृतः। तर्हि तत्र किं भवति? एका पशुव्यक्तिः गृहीता, स्वसजातीया पशुव्यक्तिः अन्या पशुव्यक्तिर्भवति। तत्र विद्यमानः यः भेदः तद् एकत्ववान्न इत्याकारक भेदः, तादृशभेदस्य प्रतियोगी भवति तदेकत्ववती व्यक्तिः। प्रतियोगितावच्छेदकं भवति इदम् एकत्वम्। अर्थात् सर्वापि एकत्व व्यक्तिः सर्वस्मिन्नपि एकत्वे स्वसजातीयनिष्ठ भेद प्रतियोगितावच्छेदकत्वम् एव समायाति, अनवच्छेदकत्वं नैव समायाति। अतएव अत्र स्वसजातीय द्वितीयरहितत्वरूपम् एकत्वं बोधयितुं नैव शक्यम्। अवगतं वा? तर्हि इदमेव अत्र प्रतिपाद्यते। अतएव पशुना यजेत इत्यादौ पशुनिष्ठतादृश एकत्वस्य विवक्षितत्वाद् अनेक पशुकर्णकयागात् न अदृष्टसिद्धिः। साजात्यं च केन रूपेण? स्वसजाति समभिव्याहृत पदार्थ संसर्गित्व विशिष्ट प्रकृत्यर्थतावच्छेदकवत्तरूपेण।
तर्हि स्वसंभिव्याहृत पदार्थ संसर्गित्व विशिष्ट प्रकृत्यर्थतावच्छेदगी पशुना चेत् इत्यत्र यदा उच्यते तदा स्वं नाम पशुना स्वसंभिव्याहृत पशुना नाम स्वं नाम तृतीया विभक्तिः स्वसंभिव्याहृत पदार्थ संसर्गित्व विशिष्ट संभिव्याहृतं पदमस्ति यज धातु तस्य यज धातोः यः अर्थः यागः तर्हि याग संसर्गित्व विशिष्ट पशुत्वरूपेण साजात्यं ग्राह्यम् तर्हि याग संसर्गित्व विशिष्ट पशुत्वरूपेण साजात्यं यदि गृह्यते तर्हि यदि याग संसर्गिणो अनेके पशवः भवन्ति तदानीं सजातीय द्वितीय रहितत्वरूपम् एकत्वं नैव बोधयितुं शक्यते। यदि याग संसर्गी केवलम् एक एव पशुर्भवति तदानीं तु तद्बोधयितुं शक्यते। तदेवाह याग संसर्गित्व विशिष्ट प्रकृत्यर्थतावच्छेदकवत्वरूपेण साजात्यं ग्राह्यं तर्हि तादृश सजातीया व्यक्तिः केवलम् एकैव व्यक्तिर्भवितव्या तदानीमेव पशुना यजेत इति वाक्येन यद्विहितमस्ति तद्विधानं संगच्छते तदानीमेव तेन यागानुष्ठानेन अदृष्टलाभः भवति अन्यथा तु अदृष्टलाभः न भवति। तथा च अयम् अभिप्रायः यदि कश्चन जनः राजा वा अत्यन्तं धनिकः स एवं चिन्तयति यत् पशुना यजेत इति प्रोक्तमस्ति तर्हि अनेक पशुकर्णकः यागः कर्तव्यः अनेके पशवः दातव्याः यज्ञे उपयोक्तव्याः इति यदि कश्चन ब्रवीति कश्चिदिच्छति तर्हि तादृशेन यागेन अदृष्टसिद्धिर्न भवति। यदि एक पशुकर्णक यागः विहितः तर्हि एक पशुकर्णक याग एव कर्तव्यः। तत्र धन धान्य संपन्नत्वेन यदि कश्चन अनेक पशुकर्णकं यागं करोति तर्हि तेन यागेन अदृष्ट सिद्धिर्न भवति इति अवगन्तव्यम्। अतः तत्र स्थलान्तरेऽपि तदेव योजयति ग्रन्थकारः। अत्र घटोऽस्ति इत्यादौ घटनिष्ठ भेद प्रतियोगितानवच्छेदक एकत्व प्रसिद्धावपि न क्षतिः। तर्हि तत्र अनया रीत्या यदा परिष्कारः कृतः तदानीं घटनिष्ठ भेद प्रतियोगितानवच्छेदक एकत्वम् अप्रसिद्धं भवति। यतोहि अत्र घटोऽस्ति यदि घटत्वेन साजात्यं गृह्यते चेत् तर्हि घटनिष्ठ भेद प्रतियोगितावच्छेदकं वच्छेदिका सर्वापि एकत्व व्यक्तिर्भवति। सर्वस्मिन्नपि एकत्वे घटनिष्ठ भेद प्रतियोगितावच्छेदकत्वमेव आयाति। यतोहि घटत्वेन साजात्यं गृहीतं चेत् तर्हि अत्र स्थले यदि एकः घटः अस्ति परन्तु अन्यत्र तु अन्यः घटः विद्यते एव तर्हि घटसजातीया व्यक्तिः अन्या घटव्यक्तिः अन्यत्र देशे विद्यमाना घटव्यक्तिर्भवति। तस्यां व्यक्तौ विद्यमानो यः भेदः एकत्ववती न तदेकत्ववती न इत्याकारकः भेदः। पुनश्च अत्र घटे एतद्देशे विद्यमाना या घटव्यक्तिः तस्यां घटव्यक्तौ विद्यमानः यः भेदः तदेकत्ववती न इत्याकारकः भेदः। तर्हि तदेकत्ववती न इत्याकारकः यः भेदः गृहीतः तस्य भेदस्य प्रतियोगितावच्छेदकं तदेकत्वं भवति। तस्यां व्यक्तौ यः भेदः गृहीतः तस्य प्रतियोगितावच्छेदकत्वम् एतद् घटे विद्यमानं यदेकत्वम् अस्ति तद् भवति। तर्हि अनया रीत्या सर्वमपि एकत्वं कस्मिंश्चिदपि घटे विद्यमानं यदेकत्वं भवति तत् स्वसजातीयनिष्ठ भेद प्रतियोगितावच्छेदकमेव भवति। किमपि स्वसजातीयनिष्ठ भेद प्रतियोगितानवच्छेदकं न भवति। सर्वमपि स्वसजातीयनिष्ठ भेद प्रतियोगितावच्छेदकम् एव भवति। तर्हि स्वसजातीयनिष्ठ भेद प्रतियोगितानवच्छेदक एकत्वस्य अप्रसिद्धिः भविष्यति। तदेव ग्रन्थकारः ब्रवीति यत् अनया रीत्या
भेद प्रतियोगितानवच्छेदकी भूतस्य एकत्वस्य अप्रसिद्धावपि काचित् क्षतिर्न भवति। किं कारणं काचित् क्षतिः कुतो न भवति? तत्र इदं कारणं यत् अनया रीत्या अस्माभिः स्वसाजात्यं नैव ग्राह्यम्, अपितु स्वसंसर्गी पदार्थनिष्ठ स्वसंसर्गित्व विशिष्ट प्रकृत्यर्थतावच्छेदकवत्वरूपेण साजात्यं ग्राह्यम्। तर्हि अत्र घटोऽस्ति इत्यत्र स्वसंसर्गित्व विशिष्ट स्वसंविव्याहृत पदार्थ संसर्गित्व विशिष्ट स्वसंविव्याहृत पदं भवति अस्ति इति पदम्, एतद्देश अत्र इति पदं। तस्य अत्र इति पदस्य अर्थः भवति एतद्देश विद्यमानत्वं। तर्हि एतद्देश विद्यमानत्व विशिष्ट एतद्देश विद्यमानत्व विशिष्ट प्रकृत्यर्थतावच्छेदकं घटत्वं। तर्हि एतद्देश विद्यमानत्व विशिष्ट घटत्वरूपेण साजात्यं गृह्यते। तर्हि एतादृशं साजात्यं तु केवलम् अस्यामेव घटव्यक्तौ आयाति, अन्यत्र अन्यस्यां घटव्यक्तौ नायाति। तर्हि एतद्देशे विद्यमाना घटव्यक्तिः तस्यां घटव्यक्तौ विद्यमानः यः भेदः तदेकत्ववान्न इत्याकारक भेदः, तस्य तदेकत्ववान्न भेदः नाम अन्यत्र घटे विद्यमानाया एकत्व व्यक्तिः तदेकत्ववान्न भेदः इति गृह्यते। तर्हि प्रतियोगितावच्छेदकम् अन्यस्मिन् घटे विद्यमानं यदेकत्वं तद्भवति। अस्मिन् घटे विद्यमानं यदेकत्वं तदेकत्वं तु प्रतियोगितावच्छेदकं न भवति, प्रतियोगितानवच्छेदकं भवति। अतएव प्रतियोगितानवच्छेदकं तदेकत्वं भवति। तादृशमेव एकत्वम् एकवचनार्थः अस्माद्धेतोः काचिदपि समस्या नास्ति, सम्यक्तया अवगन्तुं शक्यते तदेव। अतः अत्र घटोऽस्ति इत्यादौ घटनिष्ठ भेद प्रतियोगितानवच्छेदक एकत्वा प्रसिद्धावपि न क्षतिः, क्षतिर्न भवति। कुतः क्षतिर्न भवति? यतोहि एतद्देश विद्यमान घटनिष्ठ भेद प्रतियोगितानवच्छेदक एकत्वस्यैव तत्र बोधाद् इति तस्य च प्रसिद्धत्वात्। यतोहि एतद्देश विद्यमानः यः घटः घटनिष्ठः यः भेदः तस्य भेदस्य प्रतियोगितानवच्छेदकम् एकत्वमेव बोधनीयं। तादृशम् एकत्वं तु एतस्मिन् घटे विद्यमानमेव अस्ति। यतोहि अन्यत्र घटे विद्यमानं यदेकत्वमस्ति तदेकत्वं तु एतद्देश विद्यमान घटनिष्ठ भेद प्रतियोगितावच्छेदकं भवति। तत्र बोधादिति तस्य च प्रसिद्धत्वात्। एतद्देशे बहुघटसत्वदशायां तादृशवाक्यप्रयोगस्तु जात्येकत्वादेव समर्थनीयः। तथा च अयम् अभिप्रायः भवति यद् अत्र घटोऽस्ति इति प्रयोगः कदा क्रियते? यदा तत्र एकः एव घटः अस्ति तदानीं। यदा तु अनेके घटाः सन्ति तदानीम् अत्र घटः अस्ति इति प्रयोगः नैव कर्तव्यः। यथा यदि एकपशुकर्णकं यागं भवति तदानीम् एकपशुकर्णकः यागः क्रियते तदानीम् एव पशुना यजेत इति विधिवाक्यस्य संगतिर्भवति। अनेक पशुकर्णक याग सत्वे तु विधिना पशुना यजेत इति वाक्यस्य संगतिर्न भवति, इति वाक्यस्य संगतिर्न भवति। अतएव इति वाक्यस्य संगतिर्न भवति इत्यस्माद् हेतोः तत्र अनेक पशुकर्णक याग सत्वे पशुना यजेत इति विधिवाक्यस्य परिपालनं न भवति। अतएव तेन यागेन अदृष्टसिद्धिर्न भवति। तथैव अत्र बहुघटसत्वदशायाम् अत्र घटोऽस्ति इति वाक्यं नैव प्रयोक्तव्यम्। एक घटसत्वदशायामेव अत्र घटोऽस्ति इति वाक्यं प्रयोक्तव्यम्। परन्तु व्यवहारे किं भवति?
यदि अनेके घटाः सन्ति तदानीमपि एवं वाक्यं प्रयुज्यते। एवमुच्यते अत्र घटः अस्ति, तर्हि तत्र तु समस्या। यथा बहु पशुकर्णक यागे कृते पशुना यजयति इति वाक्यस्य संगतिर्न भवति। अतएव पशुना यजयति इति वाक्यस्य असंगतत्वात् तस्य वाक्यस्य परिपालनाभावात् अदृष्टसिद्धिर्न भवति। तथैव अत्रापि स्थितिः। अनेक घटसत्वदशायाम् अत्र घटोऽस्ति इति वाक्यं नैव प्रयोक्तव्यम् इति प्रश्नः समुपस्थितो भवति। तर्हि यदि प्रयुज्यते चेत् तर्हि कथं तस्य प्रयोगस्य संगतिः स्यात् इति प्रश्ने गदाधरः ब्रवीति यत् अनेक घटसत्वदशायाम् अत्र घटोऽस्ति इति वाक्यस्य प्रयोगः यदि भवति तदानीं तादृशवाक्यस्य अनेक पशुसत्वदशाया अनेक घटसत्वदशायामपि यदि तादृशः प्रयोगः भवति तर्हि तादृशप्रयोगस्यापि संगतिः कथं भविष्यति? उच्यते जात्येकत्वादेव समर्थनीयः। अर्थात तादृशः प्रयोगस्तु जात्येकत्वात् जातेः एकत्वादेव समर्थनीयः भवति। अर्थात एका या घटत्व जातिः, अर्थात अयम अभिप्रायः अनेक घटसत्वदशायां यदा अत्र घटोऽस्ति इति वाक्यं प्रयुज्यते तदा तेन वाक्येन केवलम् इदमेव बोधितं भवति यद् अत्र घटः विद्यते। एकः घटः अस्ति, अनेके वा घटाः सन्ति इति तत्र बोधने अभिप्रायः नास्ति। केवलं घटत्व जाति मतः सत्वं तत्र बोध्यते। घटत्व जाति मतः सत्वं तत्र बोध्यते। एकत्वं घटत्वे अन्वेति, पुनश्च एकत्व विशिष्टं यद् घटत्वं तादृश घटत्ववतः बोधने एव तत्र तात्पर्यं भवति इति अभिप्रायः। तर्हि एतदेव इममेव अभिप्रायं मनसि निधाय तत्र अनेक घटसत्वदशायाम् अत्र घटोऽस्ति इति वाक्यं प्रयुज्यते। तदेव उच्यते घटनिष्ठ। अतः अत्र घटोऽस्ति इत्यादौ घटनिष्ठ भेद प्रतियोगिता नवच्छेदक एकत्वा प्रसिद्धावपि न क्षतिः। एतद्देश विद्यमान घटनिष्ठ भेद प्रतियोगिता नवच्छेदक एकत्वस्यैव तत्र बोधादिति तस्य च प्रसिद्धत्वात्। एतद्देशे बहुघट सत्वदशायां तादृश वाक्य प्रयोगस्तु जात्येकत्वादेव समर्थनीयः। अर्थात एतद्देशे अनेक घट सत्वदशायां यदि अत्र घटः अस्ति इति वाक्यं प्रयुज्यते तर्हि तादृश वाक्य प्रयोगः वस्तुतः जात्येकत्वाद् एव समर्थनीयः। अर्थात जातेः एकत्वं भवति, जातिः एका अस्ति, तर्हि एका या जातिः घटत्व जातिः तादृश घटत्ववतः सत्वं तत्र बोध्यते। अतएव काचित् तत्र समस्या नास्ति, तथापि बोधः भवति इति। परन्तु इति अवगन्तव्यम्, अस्य कथनस्य अयम् अभिप्रायः भवति यद् अत्र घटोऽस्ति इति वाक्यं सर्वथा एकमेव अर्थं बोधयति इति न, अपितु तद् वाक्यं कदाचित् अन्यम् अर्थं बोधयति, कदाचित् तु अन्यम् अर्थं बोधयति। कदाचित् तु एतद्देशे विद्यमानः एक घट सजातीय द्वितीय रहितत्व रूपम एकत्वं बोधितं भवति। कदाचित् तु तादृशम् एकत्वं घटस्य बोधितं न भवति। यदा तु एक घट व्यक्तिः विद्यते तदानीम् अत्र घटोऽस्ति इति वाक्यं यदि प्रयुक्तम् अस्ति तदानीं तु सजातीय द्वितीय रहितत्व रूपम एकत्वं घटस्य बोध्यते। यदा तु अनेक घट सत्वदशायां तथा प्रयोगः भवति तथा तु तथा न बोध्यते। तर्हि
अत्रैव विरम्यते। यदि कश्चन प्रश्नः अस्ति चेत् तर्हि प्रष्टव्यः। आचार्यः हम्म। इदं स्वप्रकृत्यर्थतावच्छेदकवत्वम् इति सम्बन्धः अपि आकाङ्क्षाभास्यः एव स्वीकार्यः अस्ति। नहीं तत्र किं प्रोक्तम् अस्ति? एकत्वपदार्थस्य अर्थः कीदृशम् एकत्वम् अस्ति न इति तन्न तत्र यथा प्रतिपादितम्। व्रीहौ एकत्वस्य अन्वयः क्रियते चेत् व्रीहौ यदा एकत्वस्य अन्वयः क्रियते स्वप्रकृत्यर्थतावच्छेदकवत्वसम्बन्धेन तर्हि सः सम्बन्धः आकाङ्क्षाभास्यः। पुनः आचार्य इदम् अभेदस्य दुष्टत्वं कथं वदन्ति नैयायिकाः? दुष्टत्वं न भवति। दुष्टत्वं कथं भवेत्? दुष्टत्वं सम्बन्धत्वे आवश्यकं न भवति। इदम् आवश्यकं विशिष्टप्रतीतिनियामकत्वं सम्बन्धत्। विशिष्टप्रतीतिनियामकः भवति सम्बन्धः। तत्र दुष्टत्वं तु वैयाकरणाः योजयन्ति। नैयायिकाः दुष्टत्वं सम्बन्धे नैव योजयन्ति। तदपेक्षितं नास्ति। नास्ति। विरम्यते वा? अस्तु, नमो नमः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः।